तर्पणदीपने विदद्यात् ॐ हों ईशानमूर्धाय नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथोजयस्य सत्त्वा नोऽहं तेभ्यो करं नमः स्वाहा सकलविशेषणविशिष्टायाम् अस्यां शुभतिथौ यजमानस्य प्रतिष्ठते स्वाहा पूर्णाहुति मुहूर्तः अहेडमानो वरुणेह बोद्भिरुषकं समानाजुः प्रमोद ब्रह्मणे नमः सोममण्डलाय नमः विष्णवे नमः मण्डमण्डलाय नमः रुद्राय नमः शक्तिमण्डलाय नमः शक्तये नमः य एवं वेद बहुपराग बहुपराज्यो वा सोमेन यजते देवसभामे सवास्मै परप्रीत्यर्थं यजमानस्य पुरगनीलगोत्रोद्भवस्य चन्द्रबाबुनारायणनामधेयस्य धर्मपत्नी भुवनेश्वरी नाम्न्याः यजमानस्य कुमारस्य लोकेश नामधेयस्य धर्मपत्नी ब्राह्मणी नाम्न्याः दम्पत्योः सञ्जनितकुमारस्य देवांशनामधेयस्य तः कुटुम्बस्य जनकुलगोत्रोद्भवस्य पवनकल्याणनामधेयस्य धर्मपत्नी समेतस्य तः कुटुम्बस्य कलकलगोत्रोद्भवस्य धनिष्ठानक्षत्रे कुम्भराजो जातस्य रामनारायणरेड्डिनामधेयस्य कलकलगोत्रायाः हस्तानक्षत्रे कन्याराजो जातायाः शिरीषा नाम्न्याः कलकलगोत्रोद्भवश्च रेवती नक्षत्रे मीनराशो जातस्य कलिगिरि मुरळीमोहननामधेयस्य अन्नपूर्णा नाम धर्मपत्न्याः आयुरभिवृद्ध्यर्थं वीनपल्लिगोत्रोद्भवस्य सुरेन्द्रबाबुनामधेयस्य त्रिपुरसुन्दरी नाम्न्याः साई भार्गवी नाम्न्याः सह कुटुम्बस्य क्षेमायुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थं काणिपाककार्यवर्गसभ्यानां सह कुटुम्बानां उभयकर्तॄणां सकलश्रेयोभिवृद्ध्यर्थं भारतदेश सस्यश्यामलसिद्ध्यर्थं श्री मणिकंठेश्वर स्वामी देवता दिव्यानुग्रह प्रसाद सिद्ध्यर्थम ओं कंखं गंहंजम ओं नमो भगवते रुद्राय नमः भवलिंगाय नमः शर्वाय नमः शर्वलिंगाय सर्वशर्वेभ्यो नमस्ते ब्रह्मेन्द्राय मरुद्गणैः तद्वदेर्भ्यर्चितं योगभिः